ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे वयं भस्त्रेषाजाज्ञाद्वास्वानै पूर्वाणामपि इति सूत्रस्थं विचारं कृतवन्तः। तत्र विगतादपि गते पाठे इदं सूत्रमारब्धं। बहवः सैद्धान्तिकाः विचाराः अत्र पठिताः। तेषु एव विचारेषु तत्र स्वशब्दः संज्ञोपसर्जनार्थम् इत्युक्तं यत् तत्रैव अग्रे उक्तम् इह हि आतस्थाने इति अनुवृत्तं स्वशब्दस्य आतः विशेषणम् इति एवं रीत्या अर्थः अथवा अनुवृत्तेः अपेक्षितः सम्बन्धः व्याख्यानबलादेव स्वीक्रियते इत्यपि अस्माभिः तत्र उक्तं प्रतिपादितं। ततश्च न तु द्वैषयोः असम्भवात्, नाम तत्र आत् इत्येव न लभ्यते, अतः तस्य स्थाने ह्रस्वः अपि न भवति, एवं खलु। ततः नाप्यन्येषाम् अन्येषामपि तद्विशेषणं न भवति इत्युक्तं। ततश्च अन्येषां विशेषणत्वस्य अपेक्षैव नास्ति, यतोहि यः कोऽपि व्यभिचारः एव तत्र नास्ति इत्युक्तं। ततश्च स्वशब्दस्तु अनुपसर्जनम् आत्मीयवाची अकजर्हः, अर्थान्तरे तु न स्त्री इत्युक्तं। ततः किं संज्ञोपसर्जनीभूतस्तु कप्रत्ययान्तत्वात् भवत्युदाहरणं। तत्र निस्वका निस्विका इति रूपद्वयम्। एवञ्च आत्मीयायां स्विका, नाम आत्मीयायां गम्यमानायां तु स्विका इत्येव भवति। तच्च प्रत्युदाहरणं भवति। तद् अस्माभिः विस्तरेण पठितं। ततः उदाहरणानि यानि पठितानि तेषु परमस्विका इति कथयति नित्यमेव इत्थम्। आम्, एवम् एतद्वयं प्रत्युदाहरणं भवति। स्विका परमस्विका, यतोहि अत्र प्राधान्यं स्वशब्दस्य भवति इति कृत्वा। ततः क्रमशः उदाहरणानि उक्तानि। निर्भस्त्रका निर्भस्त्रिका, एषका एषिका, एतिके एतिकाः। तत्र यत्र षत्वं भवति तत्रैव विकल्पः भवति, अतः एषका एषिका इत्येव भवति। यत्र षत्वं, कुतः? यतोहि षत्वयुक्तस्य निर्देशः कृतः वर्तते, कृतषत्वस्य निर्देशः कृतः वर्तते, अतः एतेन द्विवचने न भवति इत्थो विकल्पः। अन्यथा एतिके इति अस्ति, एतका इत्यपि स्यात्, तत्तु नापेक्षितम्। एवमेव बहुवचने एतिकाः इति भवति, अन्यथा एतकाः इत्यपि स्यात्, तत्तु नापेक्षितम्। अतः तत्र षकारस्य श्रवणं यत्र भवति तत्रैव, एषा इति प्रथमपुरुषस्य एकवचने एव तत्र अकजि सति विकल्पेन इत्थम्। ततः अजका अजिका, ज्ञका ज्ञिका, द्वके द्विके, निस्वका निस्विका इत्यादीनि उदाहरणानि अपि क्रमशः तत्र अस्माभिः पठितानि। ततश्च अग्रे सूत्रमारब्धम् अभाषितपुंस्काच्च। तत्र सूत्रस्य अस्य अर्थः अपि अस्माभिः दृष्टः। तत्र उक्तम्
एतस्मात् विहितस्य नाम कस्मात् विहितस्य अभाषितपुंसकात् विहितस्य अस्माभिः भाषितपुंसकं किं भवति इति भाषितपुंसकः कः भवति इति तृतीयादिषु भाषितपुंसकं पुंवदगालवस्य इत्येतस्मिन् सूत्रे तत्र पठितम् एवं खलु तत्रापि अनादि इति शब्दः यदा नपुंसकलिङ्गे साध्यमानः आसीत् तस्य तृतीयातः आरभ्य पुल्लिङ्गवदापि रूपाणि भवन्ति इत्येतत् पठितुं तत्र अस्माभिः अस्मिन् विषये दृष्टमासीत्। अतः स एव भाषितपुंसकः अत्र उच्यमानः वर्तते, परन्तु तस्य निषेधः क्रियमाणः वर्तते इत्येव विशेषः। नाम भाषितपुंसकं यन्नास्ति नित्यरूपेण कस्मिन् नाम स्त्रीलिङ्गे एव सः शब्दः यदि अस्ति तदा तस्मात् विहितस्य आतः स्थाने अतः इद्वा स्यात्। नाम आतः स्थाने यः अकारः विधीयते तस्य अकारस्य इत्वा नाम विकल्पेन भवति इति सूत्रस्य अर्थः दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। निस्वक निस्विकेति स्वस्याः निष्क्रान्तेति विग्रहः निरादयः इति समासः उपसर्जनः ह्रस्वः टाप् सुपिकः सुब्लुकु कप्रत्ययान्तात् पुनष्टापि सवर्णदीर्घः इत्वविकल्प इति भावः। अभाषितपुंसकाच्च उदीजामातस्थाने इत्यनुवर्तते। आत इदिति च अभाषितः पुमान् येनिति विग्रहः विहितस्य इत्यध्याहार्यं तदाह एतस्मादिति अभाषितपुंसकादित्यर्थः इति तत्र पठितम्। एतावान् विषयः गतपाठे प्रवृत्तः। अयं च अस्माकं क्रमे त्रयोदशः पाठः स्त्रीप्रत्ययप्रकरणस्य प्रवृत्तः। अधुना तावत् अस्मत्क्रमे चतुर्दशः पाठः स्त्रीप्रत्ययप्रकरणस्य आरब्धो भवति। तत्र उक्तमेव अन्ते व्याख्यातः अयकपूर्वार्थं वचनमिदं। नाम गतसूत्रेण उदीजामातस्थाने यकपूर्वायाः तेन अत्र न प्राप्यमाणमासीत् क्व यत्र यकारः ककारः वा तत्र पूर्वं न भवति उदाहरणेषु आतः तत्रापि भवतु इत्येतदर्थम् इदं वचनम् आरब्धं वर्तते इति भावः। अतः गङ्गका गङ्गिका इति रूपद्वयं भवति। कथयति गङ्गाशब्दात् कः इति। गङ्गा इत्येतस्मात् शब्दात् क इति प्रत्ययः विधीयते। गङ्गा क इति स्थितिः जायते, एवं खलु। सः स्वार्थे वा अथवा अज्ञादादिषु अर्थेषु वा भवितुम् अर्हति। तदर्थं वयं तद्धितप्रकरणे विस्तरेण पठिष्यामः। अग्रे उच्यते केणः इति ह्रस्वः तेन गङ्गा इत्यत्र यः आ अस्ति तस्य आकारस्य क प्रत्यये परतः ह्रस्वः भवति। अतः गङ्गक इति जायते। इत्वविकल्पः तत्र इत्वस्य नाम इत्वं विकल्पेन भवति आतः सकाशात् लब्धस्य अकारस्य स्थाने। अतः इत्वाभावपक्षे गङ्गका इति, इत्वपक्षे तु गङ्गिका इति रूपं भवति। एवं खलु। ततः अग्रे कथयति विहितविशेषणस्य फलमाह। विहितविशेषणत्वं स्वीकृतं खलु। एतस्मात् विहितस्य इति विशेषेण तत्र सूत्रार्थः उक्तः खलु। विशेषतया कश्चन सूत्रार्थः उक्तः खलु। तस्य किं फलं किं प्रयोजनं तदाह किमाह
बहुव्रीहेरिति कथयति बहुव्रीहेः भाषितपुंस्कत्वात् ततः विहितस्य नित्यं बहुव्रीहेः भाषितपुंस्कत्वात् एवं कथयति ततः विहितस्य नित्यं नाम ततः विहितस्य नित्यतयैव इदम् इत्वं भवति इति कथयन्नस्ति बहुव्रीहौ यत् पदं भवति तस्य भाषितपुंसकत्वात् भवति अभाषितपुंसकत्वं न भवति इति भावः तत्र उदाह्रियते अग्रे किम् अज्ञाता अखट्वा अखट्विका तत्तु बहुव्रीहेः विषयः नास्ति परन्तु व्याख्यात्र प्रायः उदाह्रियमाणं वर्तते खलु विहितविशेषणस्य फलत्वेन या पङ्क्तिः मूले उक्ता तद्विषये उदाहरणचर्चा व्याख्यात्रा क्रियमाणा अस्ति पश्यामः किं कथयति अग्रे अविद्यमाना खट्वा यस्याः इति विग्रहे एवं खलु नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति बहुव्रीहौ कृते अविद्यमाना खट्वा यस्याः एवं खलु विग्रहः भवति अलौकिकविग्रहः कथं न खट्वा सु एवं खलु कथयति विद्यमानपदलोपे नाम अविद्यमान वस्तुतः अविद्यमान इत्येव पूर्वपदं भवति विद्यमान एतस्य लोपः क्रियते न इति अवशिष्यते न इति अवशिष्टश्चेदपि तस्य न लोपो नयः इत्यनेन लोपः भवति अतः अ अवशिष्यते अतः अ खट्वा इति भवति ततः शेषाद् विभाषा इति कवभावपक्षे गोस्त्रियोरुपसर्जनस्य इति ह्रस्वे अखट्वशब्दात् नाम नाम समासान्तः एकः कप् प्रत्ययः भवति शेषाद् विभाषा इत्यनेन विकल्पेन सह विधीयते खलु अतः यस्मिन् पक्षे कप् इति प्रत्ययो न भवति तस्मिन् पक्षे इदम् उच्यमानं वर्तते एवं किल तदेव उक्तं गोस्त्रियोः इति ह्रस्वे अखट्वशब्दात् टापि अखट्व इति शब्दात् टाप् प्रत्ययो भवति सुपि अज्ञातादौ के नाम अखट्व अखट्वा का सुब्लुकि अखट्वा का इति सिद्ध्यति तदनन्तरं केणः इति ह्रस्वे अखट्वका पुनश्चापि खट्वका इति भवति खलु कथयति पुनश्चापि अभाषितपुंस्कत्वात् विहितस्य आतः स्थाने अतः अभावान् नेत्वविकल्पः इति एवं खलु नाम अभाषितपुंसकात् विहितस्य नाम अभाषितपुंसकात् तत्र विहितः यः आत् तस्मात् नाम प्रकृते यः आत् विहितः अर्थात् यः टाप् विहितः सः अभाषितपुंसकात् न विहितः वर्तते भाषितपुंसकात् विहितः वर्तते यतोहि बहुव्रीहौ तु विशेष्यनिघ्नत्वं भवति विशेष्यनिघ्नत्वं यदि भवति तर्हि सः शब्दः तत्र कस्मिंश्चिदपि लिङ्गे प्रयोक्तुं शक्यः नाम तेन पुल्लिङ्गेपि तस्य व्यवहारः भवितुम् अर्हति अतः भाषितपुंसकत्वं तस्य वर्तते तदेव अभाषितपुंसकात् इति विहितस्य आतस्थाने अतः अभावान् नेत्वं नाम तत्र आतः स्थाने अकारः लब्धः तत्सत्यं परन्तु अतः स्थाने यः आकारः आतः स्थाने यः अकारः लब्धः वर्तते तस्य अकारस्य स्थानीभूतः यः आत् इति अथवा यः टाव् इत्यादिः प्रत्ययः सः भाषितपुंसकान् न विहितः वर्तते अभाषितपुंसकात् विहितः वर्तते अखट्व इति शब्दः अभाषितपुंसकः क्षन्तव्य अभाषितपुंसकान् न विहितः वर्तते भाषितपुंसकात् विहितः वर्तते अखट्व इति शब्दः बहुव्रीहौ सम्पन्नः इति कारणात् अस्य भाषितपुंसकत्वं भवति अतः विकल्पः न भवति परन्तु नित्यतैव तदेव कथयति अग्रे किन्तु प्रत्ययस्थात्कात्पूर्वस्यादिदाप्यसुप इति नित्यं नित्यम् इत्वम् इत्यर्थः प्रत्ययस्थात्कात् इत्यादिना सूत्रेण नित्यतैव इत्वं भवति इति भावः
सम्यक्। ततः भाषितपुंसकात् परस्य नैव अभाषितपुंसकात् परस्य इति व्याख्याने तु नाम सूत्रार्थः यथा कृतः वर्तते तथा यदि न क्रियेत कथं कृतः वर्तते बहुव्रीहेर्भाषितपुंसकात् विहितः बहुव्रीहे भाषितपुंसकत्वात् नैव सूत्रार्थः कृतः एतस्मात् विहितस्य आतः स्थाने एतस्मात् नाम कस्मात् अभाषितपुंसकात् विहितस्य विहितस्य इति एवं रीत्या विहितविशेषणत्वमादाय सूत्रार्थः यदि न क्रियेत तर्हि किं स्यात् तद् व्याख्याता कथयन्नस्ति किं कथयति अभाषितपुंसकात् परस्य इति व्याख्याने तु तादृशखट्वशब्दात् खट्वशब्दात् परस्य आतः स्थाने अतः सत्वात् इत्थविकल्पः स्यादिति भावः। एवं क्व अयं विचारः आरब्धः किं पृच्छता अयं विचारः नैव क्षणमेकं नाम अभाषितपुंसकात् परस्य एवम् नाम विहितस्य इति यदि सूत्रार्थः न क्रियेत तर्हि अभाषितपुंसकात् परस्य इति व्याख्याने तु तादृशखट्वशब्दः नाम अभाषितपुंस्कः यः खट्वशब्दः ततः परस्य आतः स्थाने अतः सत्वात् आतः स्थाने अत् भवत्येव इत्थविकल्पः स्यात् नाम इत्थस्य विकल्पः स्यादेव इति भावः। अतः एतस्मात् विहितस्य इत्युक्तं नाम अभाषितपुंसकात् विहितस्य एव सः अपेक्षितः। अभाषितपुंसकात् परस्य इति यदि वयं व्याख्यानं कुर्मः यतोहि अभाषितपुंसकात् विहितस्य इति भिन्नः विषयः अभाषितपुंसकात् परस्य इति भिन्नः विषयः भवति मानवः उक्तवान् इति व्याख्याने तु तादृशखट्वशब्दात् परस्य तादृश नाम कीदृश अभाषित क्षन्तव्यः अखट्व एवं किल अत्र कथयति तादृशखट्व नाम तदेव तत्र बहुव्रीहौ निष्पन्नः यः खट्वशब्दः तस्मात् इत्येव स्यात् खलु आतः स्थाने अतः सत्वात् इत्थविकल्पः स्यात् नाम अत्र वस्तुतः विवक्षितं किम् अस्ति व्याख्यात्रा नाम अत्र विहितस्य इति विशेषणबलादेव बहुव्रीहौ इत्थविकल्पवारणम् इत्येव वस्तुतः विवक्षितं वर्तते व्याख्यात्रा अन्यत् किमपि न। यदि नाम विहितस्य इति सूत्रार्थः न क्रियेत परस्य इत्येवं रीत्या सूत्रार्थः क्रियेत तर्हि खट्टु इति शब्दात् विहितः यदि नास्ति क्वचित् खट्टु इति शब्दात् क्वचित् पृथक्तया आकारः दृश्यमानः अस्ति यदि तस्य स्थाने यदि अकारः आगतः अस्ति तस्यापि तर्हि तत्र इत्थविकल्पः स्यात् इति भावः मानवः। अतः खट्टुशब्दादेव विहितः स्यात् सः टाप् तत्रापि बहुव्रीहौ तत्र किमुक्तं बहुव्रीहौ भाषितपुंसकत्वात् ततः विहितस्य नित्यम् ततः विहितस्य तु नित्यं भवति इत्येव परन्तु उदाहरणे तत्र उदाहरणार्थे नाम सूत्रार्थः यः कृतः तस्मिन् विषये खलु इदमुच्यमानं वर्तते नाम एतस्मात् विहितस्य आतः मानवः तर्हि तदेव अभाषितपुंसकात् विहितः यः आत् इति भवति इति परन्तु विहितस्य इति विहितविशेषणत्वं न स्वीक्रियते तर्हि भाषितपुंसकात् परतः यः आतः स्थाने लब्धः अकारः इति अर्थः स्यात्। तर्हि तादृशम् उदाहरणं किमपि यत्र अभाषितपुंसकात् आत् न विहितः वर्तते परन्तु तस्मात् परतः कस्यचित् शब्दान्तरस्य वा सः आत् वर्तते तस्य स्थाने अकारः वर्तते तस्य च
अपि विकल्पेन इत्त्वं तर्हि भवति स्म। अतः विहितविशेषणत्वम् इत्युक्तं। यद्यपि एवं रीत्या पक्षम् उद्भाव्य तत्र विप्रतिपत्तिस्थलमपि प्रकटनीयं, प्रायः अस्मिन् उदाहरणे एव इदमुच्यमानमस्ति वा इति भाति। तत्त्वबोधिनीकारः किं कथयति पश्यामः। ततो विहितस्य कथयति अविद्यमाना खट्वा यस्याः सा अखट्वा इत्यत्र शेषाद् विभाषा इति समासान्तस्य कपो वैकल्पिकत्वात् कपभावेगो स्त्रियोरुपसर्जनस्य इत्युपसर्जनः ह्रस्वे कृते पुनः अखट्वशब्दात् भाषितपुंसकात् टापि सति अज्ञातौ कप्रत्ययकेण इति ह्रस्वे अस्य विकल्पस्य अप्रवृत्तेः प्रत्यस्थात् कात् इति उत्सर्ग एव प्रवर्तते। अस्तु, यतोहि भाषितपुंसकत्वम् अस्ति इति अग्रे कथ्यते। परविशेषणत्वे त्वयं विकल्पः स्यादेव इति भावः। न, परविशेषणत्वं यदि स्वीक्रियेत तर्हि तु अयं विकल्पः स्यादेव। बहुरीहेः इति उपसर्जनोपलक्षणं तेन अतिखट्विका इत्यादावपि नित्यमेव। अस्तु, तदेव अत्र अभिप्रायः एषः एव अस्ति प्रायः बालमनोरमाकारस्यापि यावत् अहम् अवगच्छन्नस्मि। अभाषितपुंसकात् परस्य इत्येवं सूत्रार्थः क्रियते यदि भाषितपुंसकात् अभाषितपुंसकात् परस्य इत्येवं व्याख्यानं यदि क्रियते, अभाषितपुंसकात् विहितस्य इति व्याख्यानं यदि न क्रियते तर्हि तादृशखट्वशब्दात् नाम अभाषितपुंस्कभूतः यः खट्वशब्दः क्वचित् लभ्यते अथवा अभाषितपुंस्कत्वम् आम् वस्तुतः एषः विचारः यः व्याख्यात्र उच्यमानः वर्तते सः तत्र अखट्व इति शब्दस्य विषये उच्यमानः वर्तते वा इति भाति। यतोहि अखट्व इत्यत्र अखट्वा इत्यत्र यः टाप् अस्ति सः टाप् अखट्वशब्दात् विधीयते। अखट्वशब्दश्च न भाषितपुंस्कः, नाम अत्र यः टाप् अस्ति सः टाप् अखट्वशब्दात् अपि परतः वर्तते, अङ्गीकुर्मः, परन्तु सः अयं टाप् अभाषितपुंस्करूपात् न विहितः वर्तते। यस्मात् अयं परतः दृश्यमानः वर्तते सः तु अखट्वशब्दात् परतः वर्तते। एवं खलु, अखट्विका इत्यत्र उच्यमानं वर्तते इदम्। ईषत् अत्र विचारः किञ्चित् भ्रामकः अस्ति, तथापि सरलतया इदमेव अवगन्तव्यं। नाम यत्र अभाषितपुंसकादेव टाप् विहितः भवति वा न वा। इदानीम् अखट्व इति शब्दे खट्व इति शब्दः तु नाम तस्य गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः खलु क्रियते। तत्र उत्तरपदत्वेन यः खट्वा इति शब्दः वर्तते तस्य तु अभाषितपुंसकत्वमेव वर्तते खलु। अखट्व इत्यस्य अखट्वा इत्यस्य अभाषितपुंसकत्वं वर्तते, परन्तु उत्तरपदत्वेन तत्र खट्वा इति यत् प्रयुक्तं तस्य तु अभाषितपुंसकत्वमेव वर्तते। तस्मात् परतः यदि टाप् लभ्येत तदापि तत्र इत्त्वविकल्पः स्यात्। यदि विहितविशेषणं न स्वीक्रियते, परविशेषणत्वमेव स्वीक्रियते तर्हि। एवं खलु। अतः प्रकृतिविहितविशेषणत्वमेव स्वीकर्तव्यं। तस्मात् अखट्व इत्यादिषु तत्र खट्वशब्दात् न विहितः भवति टाप्, परन्तु अखट्वशब्दात् विहितः भवति इति कृत्वा इत्त्वविकल्पः न भवति, नित्यतया एव इत्त्वं भवति इति अभिप्रायः वर्तते।
अस्तु, भवन्तः अपि यथामति अत्र चिन्तनं कुर्वन्तु। मया यावत् शक्यम् अवगन्तुं यत्तं तावत् सरलीकृत्य वक्तुं यावत् शक्तं तावदुक्तम्। समीचीनम्। अग्रे कथयति। शैशिके कपित्विति। शैशिके कपितु विकल्पः एव। कथयति। न स खट्वा स इत्यवस्थायां कपिसु लुक् नाम कप् प्रत्ययः भवति एवं शेषाद्विभाषा इति शैशिकः कप् इत्युच्यते समासान्तः। एवं खलु। तत्र कथयति न स खट्वा स इत्यवस्थायां कपि सुबुलुक् नाम कप् इति समासान्तः प्रत्ययः। एवं खलु। प्रत्ययलक्षणेन भागद्वयस्य सुबन्तात् नयोस्त्यर्थानामिति बहुव्रीहि समासः। प्रत्ययलक्षणत्वेन सुब् आश्रितं भवति, तत्र बहुव्रीहि समासः च भवति। एवं खलु। अखट्वा इति जायते खलु। कथयति समासान्तः इति अनवर्थसंज्ञाबलात् कबन्तस्य एव समासत्वं नाम कबन्तस्य एव समासत्वं भवति। अतः अखट्वाक इति जायते वस्तुतः पदं। तत्रैव कथयति व्याख्याता ततश्च अखट्वाक अखट्वाक शब्दे अखट्वा इत्यंशस्य उपसर्जन स्त्रीप्रत्ययान्तसमासरूपप्रातिपदिकत्वाभावात् गोस्त्रीयोरुपसर्जनस्य इति ह्रस्वो न भवति। तत्र कारणमुच्यते। उपसर्जनस्त्रीप्रत्ययान्तसमासरूपप्रातिपदिकत्वाभावात् इति। यतोहि गोस्त्रीयोरुपसर्जनस्य इत्यस्य कृते गोशब्दः अथवा स्त्रीलिङ्गे विद्यमानः कश्चन शब्दः अपेक्षितः उपसर्जनभूतः इत्युच्यते। कथयति नापिकेणः इति ह्रस्वः न कपि इति निषेधात् नाम कपि परतः केणः इति ह्रस्वः न प्रवर्तते। अत्र कप् प्रत्ययः कप् इति प्रत्ययः समासान्तः अस्ति एव। किन्तु आपोन्यतरस्याम् इति ह्रस्वविकल्पः आपोन्यतरस्याम् इत्यनेन ह्रस्वः विकल्पेन भवति। एवं खलु। तत्र आपोन्यतरस्याम् इति किं कथयति आवन्तस्य अङ्गस्य ह्रस्वः न भवति कपि अन्यतरस्यां नाम ह्रस्वः न भवति इति विकल्पेन उच्यते। अतः पक्षे ह्रस्वः अपि भवति, ह्रस्वविकल्पः अस्ति। अतः अग्रे किं कथयति तत्र खट्वा शब्दात् विहितस्य कपः प्राग्वर्तिनः टापः नाम खट्वा का इति आसीत् खलु। वस्तुतः नञ्यपि अस्ति तत्र अखट्वा का कपः प्राग्वर्तिनः टापः अभाषितपुंसकात् विहितत्वेन नाम अभाषितपुंसकात् सः शब्दः तत्र विहितः वर्तते इति कृत्वा यदि खट्वा इत्यस्य भाषितपुंसकत्वं नास्ति कथयति तत्स्थानिकह्रस्वाकारस्य अयम् इत्थविकल्पः भवत्येव इत्यर्थः। तत्र तस्य स्थाने यः ह्रस्वः अकारः आगतः भवति केणः इत्यनेन तस्य तु इदम् इत्थम् अथवा एषः इत्थविकल्पः भवत्येव। अग्रे उक्तम् आपोन्यतरस्यामिति ह्रस्वाभावे तु अखट्वाका इत्येव बोध्यं नाम तेन यस्मिन् पक्षे ह्रस्वः न क्रियते तस्मिन् पक्षे तु अखट्वाका इत्येव प्रयोगः भवति इति भावः। सम्यक्। इति कश्चन अत्र शैशिके कपितु विकल्पः एव तत्र विकल्पस्य कथने स्वारस्यं किम् इति अत्र अस्मिन् चिन्तने विशेषतया बुद्धिः कर्तव्या भवति। एवं खलु। अस्तु, इदानीम् अत्र अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। इतः प्राक्तनं तु यत् सूत्रं तत्सूत्रस्थाः विचाराः अस्माभिः सर्वेपि कृताः एव, कर्तुं च तत्र यत्नः विहितः।
अग्रे सूत्रं भवति आदाचार्याणाम् इत्यस्ति अग्रे सूत्रं। सूत्रे द्वे पदे स्तः आत् इति एकं पदं वर्तते, आचार्याणाम् इति च अपरं पदं वर्तते। तत्र आत् इति प्रथमान्तं भवति, आचार्याणाम् इति षष्ठ्यन्तं भवति। प्रकृते प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुपः अस्य अनुवर्तनं भवति। ततश्च भस्त्रीषाजाज्ञाद्वा नै पूर्वाणामपि इत्यस्मात् नै पूर्वाणामपि इत्यनुवर्तते। उदीचामातस्थाने यकपूर्वायाः इत्यतः आतस्थाने इति अनुवर्तते। अभाषितपुंसकाच्च इत्यस्मात् सूत्रात् अभाषितपुंसकात् इत्यनुवर्तते। अतः सूत्रार्थः आयाति अथवा शेषपूरणेन सूत्रार्थः उच्यते पूर्वसूत्रविषय इति। मूले पश्यामः, पूर्वसूत्रविषये आद्वा स्यात्। नाम अभाषितपुंसकात् विहितस्य आतः स्थाने अतः इत्यर्थः। नाम अभाषितपुंसकात् विहितः यः आत्, आप्रूपः आ, तस्य स्थाने यः अत् नाम यः ह्रस्वः जातः वर्तते तस्य विकल्पेन इत्वम् इति खलु। नैव, तस्य विकल्पेन आत्वम् इति वा इति चिन्तयामि। तत्र रूपं तु मूले प्रदत्तं किं, गङ्गाका इति खलु। आम्, गङ्गाका तद् आत्व नाम प्रकृते आत्वविकल्पः क्रियमाणः वर्तते, तेन आत्वं क्रियमाणं वर्तते। अतः तदेव गङ्ग एतस्मात् शब्दात् टाप् भवति। ततः कप् प्रत्ययः केणः इत्यनेन ह्रस्वः, नाम गङ्गा क केणः इत्यनेन ह्रस्वः गङ्गक इति भवति। गङ्गक इत्यवस्थायां पुनः स्त्रियां टाप्। इदानीम् आदाचार्याणाम् इत्यनेन सूत्रेण तदेव यः आतः स्थाने अकारः लब्धः वर्तते, गकारोत्तरवर्ती अकारः, तस्य स्थाने विकल्पेन आदादेशः, एवं खलु। अतः पक्षे इकारोऽपि भविष्यति इति भावः। अतः गङ्गाका पक्षे गङ्गिका इति रूपमपि भविष्यति इति, एवं खलु। अतः आहत्य त्रीणि रूपाणि लब्धानि खलु। प्राक्तनसूत्रेण तु रूपद्वयं लब्धं भवति, गङ्गका गङ्गिका। एतेन गङ्गाका इत्यपि एकं रूपं लब्धम्। अपि च पक्षे गङ्गिका इति तु इत्वयुक्तं रूपं तु अस्ति एव, तद्रूपद्वयं तु अस्ति एव यत् प्राक्तनसूत्रेण साधितम्। एतेन सूत्रेण आत्वम् एकं नूतनं कार्यं कृतम्। अतः त्रिविधानि रूपाणि एतावता प्राप्तानि, गङ्गका गङ्गिका गङ्गाका एवम्। अग्रे कथयति उक्तपुंसकात् तु शुभ्रिका इति। उक्तपुंसकात् नाम भाषितपुंसकात् कथयति व्याख्यातः। शुभ्रशब्दः विशेष्यनिघ्नः अनियतलिङ्गः। अतः भाषितपुंसकत्वं भवति वा अभाषितपुंसकत्वम् इति चेत् भाषितपुंसकत्वं भवति, अर्थात् उक्तपुंसकत्वं भवति। कथयति ततः स्त्रियाण्टापि शुभ्रः शब्दात् कः, एवं खलु। अतः शुभ्रा का केणः इति ह्रस्वः, शुभ्रका पुनष्टा शुभ्रका इति कथयति। अत्र कात् पूर्ववर्तिनः टापः अभाषितपुंसकात् विहितत्वाभावात् तत्स्थानिकस्य अतः नेत्वविकल्पः। तत्र यः विद्यमानः अकारः नाम आतः स्थाने आगतः अकारः, तस्य इत्वविकल्पः नाम आतः इत्वविकल्पः न भवति इति भावः।
इत्त्वम् एव भवति इति भावः तदेव। किन्तु प्रत्ययस्थातकात् इति नित्यम् इत्त्वम् इत्यर्थः, नित्यतैव इत्त्वं भवति इति भावः। अतः शुभ्रिका इत्येव रूपं तत्र भवति। अतः अभाषितपुंसकानां शब्दानां विषये एवं त्रैरूप्यम् अस्माभिः मनसि स्थापनीयम्। कथयति अनुपसर्जनात् इत्यधिकारस्य उत्तरावधिमाः इति। नैव, इतः पूर्वं सूत्रारम्भः खलु कर्तव्यः। अस्तु, सूत्रमस्ति अग्रे, अनुपसर्जनात् इति। न उपसर्जनम् अनुपसर्जनम् एवं खलु, तस्मात् अनुपसर्जनात् एवम् अत्र विग्रहः कर्तव्यः नञ्तत्पुरुषत्वेन। कथयति मूले अधिकारोऽयं, नाम अधिकारसूत्रमिदं वर्तते। ततः अग्रे कथयति तदेव व्याख्याता अग्रिमं विषयं प्रति प्रवेशयन्नस्ति। किमुक्तमासीत्? अनुपसर्जनात् इत्यधिकारस्य उत्तरावधिमाः, नाम क्व यावत् अयम् अधिकारः गच्छति। यूनस्तिरित्यभिव्याप्येति, नाम कथयति यूनस्तिः इति अभिव्याप्य। अनुपसर्जनात् इति चतुर्दशं सूत्रं वर्तते अस्य प्रथमपादस्य चतुर्थाध्याये विद्यमानस्य प्रथमपादस्य। ततः तत्र सप्तसप्ततितमं सूत्रं भवति, किं यूनस्तिः इति। तावत्पर्यन्तम् अयम् अधिकारः गच्छति। कथयति यूनस्तिः इत्यत्र अपि अयम् अधिकारः न तु ततः प्राक् इत्यर्थः इति अभिव्याप्य इति कथयति। नाम यूनस्तिः इति सूत्रमपि अस्मिन् अधिकारे अन्तर्भवति, ततः प्राक् इति न, तद् अभिव्याप्य इति भावः। कथयति अत्र व्याख्यानमेव शरणं, नाम व्याख्यानबलादेव इदम् उच्यते। व्याख्यानं च लक्ष्यं दृष्ट्वा भवति। सम्यक्। अग्रे कथयति अत्र यद् वक्तव्यं तद् यूनस्तिः इत्यत्र वक्ष्यते, तत्र इतोपि वक्तव्यमस्ति। स्त्रियाम् इति अधिकारस्य प्रयोजनं नैव, अनुपसर्जनात् इत्यस्य अधिकारस्य इति अधिकारपरिधौ यूनस्तिः इति तिप्रत्ययविधायकस्य सूत्रस्यापि अन्तर्भावः कुतः इति तत्रैव वक्ष्यामः इति। अग्रे अग्रिमा या पङ्क्तिः अस्ति अयमेव इत्यादिना मूले, तस्याः पङ्क्तेः समन्वयनाय अथ तस्याः पङ्क्तेः समन्वयनं भवतु इत्यर्थं ततः पूर्वम् अवतरणिकां कथयन् अस्ति, पीठिकां कथयन् अस्ति व्याख्याता। तद् एकवारं जागरूकतया पठामः। कथयति ननु बहवः कुरुचराः यस्यां सा बहुकुरुचरा नदम् अतिक्रान्ता अतिनदा इत्यादिषु उपसर्जनेषु, अत्र समासशक्तिकारणात् उपसर्जनत्वम् अर्थात् गौणत्वं भवति खलु। कुरुचरनदादिशब्देभ्यः टिड्ढाणै इत्यादिना, यतोहि कुरुचर यः वर्तते सः टिदन्तत्वं भजते, नद इति शब्दोऽपि टिदन्तत्वं भजते। नदट् इति शब्दः भवति तत्र, अग्रे पठिष्यते। कथयति इत्यादिना विधीयमानानां ङीबादिप्रत्ययानां प्रसक्तिरेव नास्ति। कुतः? समासप्रत्ययविधौ तदन्तविधिप्रतिषेधात्। पूर्वं पठितं खलु अस्माभिः, तदन्तविधेः प्रतिषेधः पठितः खलु। समासप्रत्ययविधौ प्रतिषेधः। कथयति तस्मात् अनुपसर्जनाधिकारो व्यर्थः
अतः अनुपसर्जनाधिकारः कुतः कर्तव्यः? वैयर्थ्यं खलु तस्य। कथयति इत्यत आह अयमेव इति, नाम अयमेव स्त्रीप्रत्ययेषु तदन्तविधिं ज्ञापयति। अयमेव नाम तदपि कथयति अग्रे। अनुपसर्जनात् इत्यधिकारः एव अयं स्त्रीप्रत्ययेषु तदन्तविधिं ज्ञापयति इत्यर्थः। एतच्च भाष्ये स्पष्टम्। मानवः तत्फलं तु वनोरच इत्यत्र वन्नन्तान्तलाभः इत्यादि ज्ञेयम्। एवं खलु तत्र अस्माभिः पूर्वं वनोरच इति सूत्रं पठितं खलु। तत् सप्तमं सूत्रं वर्तते। तर्हि एकः विषयः, एका जिज्ञासा जायते, नाम उक्तं खलु, नाम अयम् अधिकारः एव आमां स्त्रीप्रत्ययेषु, अस्मिन् अधिकारे पठितं सूत्रमिति अपेक्षितं नास्ति। स्त्रीप्रत्ययेषु अयमेव अधिकारः यः आरब्धः वर्तते, स्त्रीप्रत्ययेषु तदन्तविधिः भवति इति तत्र तदन्तविधिं ज्ञापयति इति भावः। परन्तु तत्र पक्षः कः उपस्थापितः? नाम पूर्वमुक्तं खलु कुरुचराः, बहवः कुरुचराः यस्यामिति बहुकुरुचरा नदमधिक्रान्ता इति अतिनदा इत्यादिषु उपसर्जनेषु कुरुचरनदादिशब्देभ्यः टिड्ढण इति विधीयमानानां ङीबादिप्रत्ययानां प्रसक्तिरेव नास्ति। कुतः? यतोहि तत्र विद्यमानः कुरुचरशब्दः अपि च अयं कः नदटि इति शब्दः उपसर्जनभूतः वर्तते। कुरुचर इत्यत्र चर इति शब्दः यस्मात् टप् प्रत्ययः कृतः वर्तते। कुतः? यतोहि समासप्रत्ययविधौ तदन्तविधेः प्रतिषेधात्। नदट् इत्यत्रापि न भवति, यतोहि प्रत्ययविधिः अस्ति, अतः तत्र अतिनदा अतिनद इति शब्दात् अपि तदेव अनुपसर्जनत्वात् तत्र नाम समासः वर्तते इति कृत्वा प्रत्ययविधौ तदन्तविधेः नाम समासप्रत्ययविधौ तदन्तविधेः निषेधः उक्तः वर्तते। तर्हि तस्य निषेधकारणात् अनुपसर्जनात् इति अधिकारः व्यर्थः भवति इति वक्तुं शक्यते वा? तदेव विस्तरेण तु अत्र भाष्यमेव द्रष्टव्यं स्यात्। आमाम्, अत्र विषयः अस्ति, नाम प्रकृते प्रत्ययविधिः वर्तते। ङीप्रत्ययः खलु अत्र क्रियमाणः वर्तते। अतः नाम शब्देषु ङीप् विधिः न भविष्यति। कुतः? यतोहि ङीप् कश्चन प्रत्ययविधौ तदन्तविधिः नास्ति। अतः स्वयमेव तत्र तदन्तेभ्यः नाम प्रत्ययस्य अनपेक्षा खलु भविष्यति। यतोहि अग्रे प्रत्ययाः विधेयाः वर्तन्ते अस्माभिः। तर्हि प्रत्ययविधौ तु तदन्तविधिः न भवत्येव। प्रत्ययविधौ यदि तदन्तविधिः न भवत्येव तर्हि तत्र अनुपसर्जनात् इत्यस्य वक्तव्यस्य अपेक्षा का अस्ति? अनुपसर्जनात् इत्यनेन किं बोध्यते? यत्र प्राधान्यं वर्तते तस्य शब्दस्य, तस्मादेव प्रत्ययः भवतु, ङीवादयः प्रत्ययाः भवन्तु, वा न वा? परन्तु तत्तु प्रत्ययग्रहणे तदन्तविधिः न भवति। समासप्रत्ययविधौ तदन्तविधिर्नास्ति इति खलु पठितं। तर्हि प्रत्ययविधौ तदन्तविधिः न भवति इति स्पष्टता अस्ति एव खलु। अतः तदर्थम् अनुपसर्जनात् इति अधिकारस्य अपेक्षा का अस्ति? अनुपसर्जनात् इत्यनेन यत्र उपसर्जनत्वं नास्ति तत्तच्छब्दस्य ततः प्रत्ययः न स्यात् इत्येतदर्थं खलु। परन्तु तदन्तविधेः तु निषेधः तत्र नाम तदन्तविधेः निषेधकारणात् प्रकृते ङीवादयः प्रत्ययाः निवृत्ताः एव भवन्ति। अतः अनुपसर्जनात् इति
अधिकारस्य अधिकारारम्भस्य प्रयोजनं किम् व्यर्थं खलु स्यात् इत्युच्यते इति चेत् तथा न व्यर्थं सत् अत्र सिद्धान्तः एवम् आविष्क्रियते नाम अयमेव स्त्रीप्रत्ययेषु तदन्तविधिं ज्ञापयति इति नाम अयमधिकारः यः आरब्धः सः अधिकारः व्यर्थः सन् ज्ञापयति यत् स्त्रीप्रत्ययेषु तदन्तविधिः भवति इति भावः सम्यक् अतः अनुपसर्जनात् नाम तदन्तेभ्यः अपि स्त्रीप्रत्ययाः भवन्ति इति एतस्य सिद्धान्तस्य ज्ञापने अयम् अधिकारः अधिकारः सफलः भवति इति भावः एवं खलु अन्यथा तत्र प्रत्ययविधौ तदन्तविधेः तु स्वतैव निषेधः जायते समासकारणाच्च तेषां तदन्तत्वं लभ्यते तस्य निषेधो भवति अतः तत्र गौणात् न भवतु स्त्रीप्रत्ययः प्रधानादेव भवतु स्त्रीप्रत्ययः इति वचनस्य वक्तव्यस्य अपेक्षैव नास्ति व्यर्थः अधिकारः इति चेत् व्यर्थः नास्ति व्यर्थः सन् कञ्चन सिद्धान्तविशेषं ज्ञापयति कं सिद्धान्तं ज्ञापयति यत् तदन्तेभ्योऽपि स्त्रीप्रत्ययः भवन्तु इति एवं खलु तत्र व्याख्याता अग्रे कथयन्नस्ति तत्फलं तु वनोरच इति वन्नन्तान्तलाभः इति ज्ञेयम् तदन्तविधिः अत्र भवति इति कृत्वा वन्नन्तं तु लभ्यते एव तत्र वन्नन्तान्तलाभोऽपि वन्नन्तान्तस्यापि तत्र प्राप्तिः भवति इति वन्नन्तान्तादपि प्रत्ययः भवति इति तस्य प्रयोजनं विशेषेण तत्र उच्यमानम् अस्ति व्याख्यात्र अस्मिन् विषये अस्माभिः पूर्वमपि पठितं तत्र परिभाषा अपि काचित् पठिता प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति पुनः तदन्तविधेः अपि तत्र प्रवृत्त्या एतादृशः अर्थः लब्धः इति भावः कः वन्नन्तान्तात् इति अग्रे कांश्चन विचारान् कथयन्नस्ति तानपि पठामः कथयति ननु स्त्रीप्रत्ययेषु तदन्तविध्यभावेऽपि तदन्तविधिः यदि न क्रियते चेदपि नद इव आचरति नदा स्त्री इत्यादिषु आचारक्विबन्तप्रकृतिककर्तृकुबन्तेषु ङीवादिनिवृत्तये अनुपसर्जनाधिकारस्य आवश्यकत्वात् कथं तस्य स्त्रीप्रत्ययविधिषु तदन्तविधिज्ञापकता इति चेत् न पूर्वपक्षिणा कश्चन सिद्धान्तः उपस्थापितः एवं खलु नाम एकं तत्र निदर्शनं प्रदत्तं नद इव आचरति नदा तत्र टाप् विहितः वर्तते कथयति इत्यादिषु आचारक्विबन्तप्रकृतिकक्विबन्तेषु नाम आचारार्थे तत्र क्विप्रत्ययः क्रियते तादृशप्रकृतिककर्तृकुबन्तेषु नाम यत्र कर्त्रार्थे क्विप्रत्ययः विहितः वर्तते ङीवादिनिवृत्तये नाम ङीवादयः तत्र न भवन्तु अनुपसर्जनात् इति अधिकारस्य आवश्यकत्वं नाम नाम तत्र उपसर्जनत्वं भवति शब्दस्य मूलतः विद्यमानस्य शब्दस्य उपसर्जनत्वं न तिष्ठति उपसर्जनत्वं भवति अनुपसर्जनत्वं न तिष्ठति अनुपसर्जनत्वं न तिष्ठति इति कारणात् ततः ङिवादिप्रत्ययाः न भवेयुः इत्येतदर्थम् अनुपसर्जनात् इत्यस्य आवश्यकता अस्ति तर्हि कथं तेन स्त्रीप्रत्ययविधिषु तदन्तविधिः ज्ञाप्यते यदि तु सूत्रान्तस्य अन्यत्र अपेक्षा एव न स्यात् प्रयोजनमेव न स्यात् तदा तु वैयर्थ्यं वक्तुं शक्यते स्म परन्तु तथा नास्ति खलु इति चेत् नाम एवं यदि भवान् कथयति एवं प्रयोजनान्तरं भवान् प्रतिपादयति तथा न भवति कुतः कथयति अनुपसर्जनाधिकारस्य स्त्रीप्रत्ययविधिषु तदन्तविधिज्ञापनार्थत्वपरभाष्यप्रामाण्येन
स्त्रियाम् आचारकुवन्तप्रकृतिकर्तृकुवन्तानाम् अनभिधान उन्नयात् इत्यर्थः। तादृशः प्रयोगः न भवन्ति, तेषाम् अभिधानमेव न भवति। यतोहि भाष्यकारेण अत्र स्त्रीप्रत्ययेषु तदन्तविधिः भवतु इत्येतदर्थम् अनुपसर्जनात् इत्यस्य अधिकारस्य फलम् उक्तं वर्तते। अतः भाष्यव्याख्यानसामर्थ्यात्, भाष्यप्रामाण्यसामर्थ्यात् भवता यदिदम् उच्यमानं वर्तते, नाम आचारकुवन्तप्रकृतिकर्तृकुवन्तात् तत्र ङीवादिनिवृत्तये अनुपसर्जनात् इत्यस्य अपेक्षा अस्ति इति तद् अस्माभिः अङ्गीकर्तुं न शक्यते। कुतः? यतोहि तत्र भाष्यविरोधः भवति, किञ्च तादृशानां प्रयोगाणाम् अभिधानमेव न भवति, ते न प्रयुज्यन्ते, व्यवहारे न सन्ति ते प्रयोगाः। अतः तादृशी अतिरिक्ता व्यर्था वा कल्पना भवता न कर्तव्या इति उच्यते। इति मूले अनुक्तोऽपि कश्चन विषयः तत्र उक्तः, यावत् शक्यम् अवगन्तुं यत्नः कर्तुं शक्यः, अन्यथा क्लेशो नास्ति। एवं तर्हि अग्रे सूत्रम् इदानीम् आरब्धव्यं वर्तते। अपि च इतः परं बुद्धौ च इदं स्थापनीयम् अनुपसर्जनादेव शब्दात् प्रत्ययः भविष्यति। सूत्रं वर्तते टिड्ढाणैं द्वैसजदग्निं मात्र च तयप्ठक्ठिं कैं क्वरपः इति। व्याख्याता कथयति टित् ढ अण ऐं द्वैसच दध्नै मात्र च तयपठकठैं कैं क्वरप् येषां द्वादशानां समाहारद्वन्द्वात् पञ्चम्येकवचनं, पञ्चम्येक ककारः लुप्तः अस्ति मध्ये, सः योजनीयः क अ क एवं खलु। समाहारः वर्तते अत्र टिड्ढाणै द्वैसजदग्नै एकमेव पदमस्ति अस्मिन् सूत्रे, पञ्चमी विभक्तेः एकवचनं वचनान्तं। तर्हि ट इति यस्य सः टित्, टिच्च ढश्च अणच द्वैसच्च दग्नञ्च मात्रच्च तयप्च ठक्च ठञ्च खञ्च क्वरप्च एकादशविषयाः सन्ति इति चिन्तयामि। द्वादश टित् ढ अण ऐं द्वैसज् दग्नै मात्रच् तयप् ठक् ठञ् कैं क्वरप्, क्वरप् अपि अस्ति खलु, क्वरप् च। टिड्ढाणै द्वैसज् दग्नै मात्रच् तयप् ठक् ठञ् कैं क्वरप्, तस्मात् टिड्ढाणै द्वैसज् दग्नै मात्रच् तयप् ठक् ठञ् कैं क्वरपः इत्येवम् अत्र विग्रहो ज्ञेयः। ततः तदेव ढादयः एकादशप्रत्ययाः, नाम एकादशप्रत्ययाः ढादयः पठिताः वर्तन्ते। टितः अपि पृथक्तया पठिताः वर्तन्ते। कथयति प्रत्ययग्रहणपरिभाषया तदन्तग्रहणं, प्रत्ययग्रहणे तदन्ताः ग्राह्याः। केवलानां प्रत्ययानां तु प्रयोगः न भवति खलु इति कृत्वा कथयति टित्तु प्रत्ययः अप्रत्ययश्च, नाम टित् प्रत्ययोऽपि भवति अप्रत्ययोऽपि भवति, नाम कश्चन शब्दोऽपि टित् भवितुमर्हति, कश्चन प्रत्ययोऽपि टित् भवितुमर्हति। अतः तत्र टित् प्रत्यय एव ग्राह्यः इति नास्ति। अग्रे कथयति टिदादिभिश्च प्रातिपदिकात् इत्यधिकृतं विशेष्यते, विशेषणत्वात् तदन्तविधिः। ततश्च टिदन्तात् ढाणादिप्रत्ययान्ताच्च, ढाणादिप्रत्ययान्तान्ताच्च, प्रत्ययान्ताच्च, क्वचित् प्रत्ययान्तात् इत्यपि पाठः वर्तते। अस्तु, प्रातिपदिकात् इति लभ्यते, नाम तादृशः तत्र तादृशः कश्चन शब्दः यः टित् प्रत्ययान्तः अथवा स्वयं टित् भवति, अथवा एते ढाणादयः यस्य अन्ते भवन्ति, अथवा ढाणाद्यन्तः यः वर्तते तदन्ताः च ये शब्दाः वर्तन्ते, तेभ्यः शब्देभ्यः अथवा तादृशेभ्यः प्रातिपदिकेभ्यः तत्र
ङीप् इति प्रत्ययः भवति इति। एवं खलु प्रकृते ऋणेभ्यो ङीप् इत्यतः ङीप् इत्यनुवर्तते। अस्तु, अग्रे किं किं कथयन्नस्ति पश्यामः। अजाद्यतष्टाप् इत्यस्मात् अतः इत्यनुवृत्तं तेन प्रातिपदिकं विशेष्यते तदन्तविधिः। अदन्तं प्रातिपदिकम् अपेक्षितम्। अनुपसर्जनात् इत्येतत् श्रुतेषु टिदादिषु एव अन्वेति न तु तदन्तेषु इति। अनुपसर्जनात् इति यः अधिकारः श्रुतेषु टिदादिषु एव अन्वेति, नाम टिदादिषु एव तस्य अन्वयः वर्तते, न तु तदन्तेषु। टिदाद्यन्तेषु नान्वेति। स्त्रियाम् इत्यधिकृतं तदाह अनुपसर्जनं यट्टिदादि इत्यादिना। सूत्रार्थः मूले द्रष्टव्यः। अनुपसर्जनं यट्टिदादि, टिदादयः एते ये अनुपसर्जनभूताः वर्तन्ते तदन्तमिति इत्युक्तम्। टिदन्तं ढादिप्रत्ययान्तं चेत्यर्थः। एवं खलु। अग्रे किमुक्तं सूत्रार्थे? अनुपसर्जनं यट्टिदादि तदन्तं यत् अदन्तं। टिदादयः अपि च ढप्रत्ययान्तादयः ये अदन्ताः वर्तन्ते, अदन्तत्वम् अपेक्षितं, यतोहि अजाद्यतष्टाप् इत्यतः अतः इत्यनुवर्तते इत्युक्तमेव। तदन्तं यददन्तं प्रातिपदिकं ततः स्त्रियां ङीप् स्यात्, ततः स्त्रीत्वविवक्षायां ङीप् प्रत्ययो भवति इति भावः इति सूत्रस्य अर्थः। व्याख्याता अग्रे कथयति। किं कथयति इति चेत् टिदन्तं ढादिप्रत्ययान्तं च इत्यर्थः। अस्तु, तदुक्तमेव। अग्रे कथयति टित् त्रिविधः, टिति त्रैविध्यं भवति इत्युक्तम् इत्युच्यते। कथयति प्रत्ययः प्रातिपदिकं धातुश्च। एवं प्रत्ययोऽपि टित् भवति, प्रातिपदिकमपि टित् भवति, धातुरपि टित् भवति। तत्राद्यम् उदाहरति, क्रमशः उदाहरिष्यति। उदाहरन् अस्ति, नाम टित् यत् प्रातिपदिकं तस्मात् ङीपः उदाहरणं प्रस्तौति। कुरुचरीति। एवं खलु। प्रत्ययान्तं ततः प्रातिपदिकान्तं, नाम प्रातिपदिकम् एव टित् यद् भवति तत्पश्चात् उदाहरिष्यति। टित् प्रत्ययान्तस्य उदाहरणं दीयमानम् अस्ति। कथयति कुरुषु चरति इति अधिकरणे, कुरुषु चरति इति अधिकरणे उपपदे, नाम कुरुषु इति अधिकरणे सप्तमी वर्तते इति भावः। तादृशे अधिकरणाख्ये उपपदे सति चर गतिभक्षणयोः इति धातोः चरेष्टः इति कर्तरि, व्याख्याता कथयन्नस्ति खलु, चरेष्टः इति कर्तरि टः, कर्तरि टप् प्रत्ययः भवति, अग्रे पठिष्यते अस्माभिः कृतप्रत्ययेषु। अतः कुरु चर् टकारः इत् उपपदसमासः भवति। अयं समासोऽपि अग्रे पठिष्यते। उपपदमतिङ् इत्यत्र उपपदसमासः। अतः किं जायते? कुरु चर् कुरुचर। एवं खलु। अतः ङीप् इति प्रत्ययः भवति, यतोहि टिदन्तत्वम् अस्य वर्तते। कुरुचर इ यस्येति चैत्यनेन रेफोत्तरवर्तिनः अकारस्य इति संज्ञा भवति। कुरुचर् इ कुरुचरी इति रूपं तत्र सिद्धं भवति। अत्र अन्येपि केचन विचाराः सन्ति उच्यमानाः। क्रमशः अन्यानि अपि उदाहरणानि कथयिष्यन्ते। अन्यांश्च विशेषान् अत्र बहुविधान् वयं पठिष्यामः। बहवः सैद्धान्तिकाः विचाराः पठिष्यन्ते। तत्सर्वम् अनुपदम् अस्माभिः स्फुटीकरिष्यते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः
चतुर्दशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।